कारूपिण्य जं जं जम्बनादिनी भ्रां भृं भ्रुं भैरवी भद्रे भवान्ये ते नमो नमः। अं कं चं तं तं पं सं विं दुं ऐं विं हं छं धिजाग्रं त्रोटे त्रोटे दीप्तं कुरु कुरु स्वाहा। पं पिं पूर्व पं पिं पुं पार्वती पूर्णा खां खिं खुं खेचि तथा शां सिं सुं सप्तति दिव्या मंत्र सिद्धिं कुरु मे। इदं तु कुञ्जिका सूत्रं मंत्र जागर्ति हेतवे अभक्तेनैव दातव्यं गुप्तं रक्ष पार्वती। यस्तु कुञ्जिकया देवी नाम सप्ततिं पठेत् न तस्य जायते सिद्धिरनिरोधमथा। इति श्रीरुद्र्यामणि गौरी तंत्रे श्री पार्वती संवादे कुञ्जिका सूत्रं सम्पूर्णम्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। देहि सौभाग्यम आरोग्यम देहि मे परमं सुखम रूपम देहि जयं देहि यशो देहि दुषो जहि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपम देहि।